ब्रह्मचारी सहोवाच प्रक्षोदयाम् पातिः यद्वै ब्रह्मचारिम् प्राणवत्यप्रक्षः मूर्धा देव्यपरिष्यतो अहमुपाचार्याच्छ्रेयान् भविष्यामि यो वा सावित्रे समवादिष्टेति तस्मात् सावित्रेण संवदेत स यो हवे सावित्रम् विदुषा सावित्रे संवदते सः अस्मिन् श्रियम् दधाति अनुभवा अस्मासोतपन्त्रियम् मन्यते अन्वस्मै श्रेस्तपो मन्यते अन्वस्मै तपोबलम् मन्यते अन्वस्मै बलम् आत्मनिश्चितः आत्मा हृदये हृदयम् मयि अहमृते अमृतम् ब्रह्मणि पुनर्म आत्मा पुनरायुरागातो पुनः प्राणः पुनरागोतमागातो वैश्वानरोरश्मिभिर्वावृधानः अन्तस्तिष्ठत्वमृतस्य गोपाः प्रजापतिर्देवानसृजत